सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः। संकल्पः हस्ते जलाक्षतभुजपाणिं गृहीत्वा संकल्पं स्मरेयुः। ओं तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत्। ओं विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्तमानस्याद्य श्रीब्राह्मणोऽणिये द्वितीयप्रारथे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्याव्रते कदेशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्टि संवत्सराणां मध्ये पिङ्गलनामाब्दसंवत्सरे श्रीसूर्ये सौम्यायणीयाम्यगूलः ग्रीष्मऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीया अद्य द्वादश्यायां महापर्वणपुण्यतिथौ भौमवासराणविदायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे सुग्रहेषु यथा यथा राशिस्थान स्थितेषु तत्सु एवं ग्रह गुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः समस्तदेशवासिनां प्रतिनिधिभूतोऽहम् आत्मनः श्रुतिस्मृतिपुराणोक्त वेदोक्तशास्त्रोक्त पुण्यफल्यप्राप्त्यर्थम् शरीरे आरोग्यता प्राप्त्यर्थम् सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थम् विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये। तत्रादौ निर्विघ्नतासनसिद्ध्यर्थम् आदौ गणेशयम्बिकयोः स्मरणं च करिष्ये। ॐ मङ्गलानां द्वा गणपतिगुं हवामहे प्रियाणां द्वा प्रियपतिगुं हवामहे निधीनां द्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम् अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन स षष्ठ्य स्वगः सुभद्रिकां कम्बेलवासिनीं ध्यानं समर्पयामि श्रीगणेशाम्बिकाभ्यां नमः। मातेश्वरी गङ्गादेवी पूजनम् अथ ध्यानम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निहता प्रणता स्मताम् ध्याये ध्यानं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। एतानि पाद्यम् अर्घ्यं मुखे आत्मनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि यथ पयस्नानम्। ॐ पयः पृथिव्यां पयवो खदे घुपय दिव्यन्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम्। पयस्नानं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। पयस्नानान्ते शुद्ध्योदकस्नानम्। ॐ देवस्य त्वा सविदुः प्रसवे स्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां शुद्ध्योदकस्नानीयं जलं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। गन्धाक्षतपुष्पाणिम्। ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां गणेशणीं ईश्वरीं सर्वभूतानां दामिहो बभ्वये श्रियाम् अक्षण्णमीमदन्तसवप्रिया अधूखदा
स्तोखद स्वभानवो विप्राणविष्ठयामदि जोजान्विन्द्रदे हरे ओखदेः प्रतिमोदध्वं पुक्पवदेः प्रसूवरेः असवा इव सजिद्वरेर्पेरुदा पारैष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परि हेवाणो दुर्भे व्रदनुसहद्रेण सदेन च नमो विल्मिने जगवजिने च नमो बर्मिने च बरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदं विस्तुर्विजग्रमेत्रे धानि दधे पदम् समूढमसि अवाग्गुसुरे स्वाहा गन्धाक्षतपुष्पाणिं दुर्वाङ्कुराणि बिल्वपत्राणि वा तुलसीदलानिं समर्पयामि मादेश्वरि गङ्गादिव्यै नमः ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिम्बरिबाधमानः हस्तगणो विश्वाभ्ययुणानि विद्वान् पुमान् पुमाग्गुसम्बरिबादुभिस्वदः सिन्धोरिव प्राध्वणे सुधनासोपादप्रमीयः पदयन्ति जिह्वाहाद्रितस्य धारा हरुकोणपाजी काष्ठाभिन्दण्डोर्मिभिः पिण्वमाणः सौभाग्यद्रव्याणि सिन्दूराभूषणम् समर्पयामि मादेश्वरि गङ्गादिव्यै नमः नैवेद्यमा ॐ नाभ्या आसीदन्तरिक्षगो शेष्णोर्द्यौः समवर्तदापद्भ्याम्भो मृदिजा श्रोत्रार्दधा लोकां अकल्पयं न नैवेद्यं निवेदयामि निवेद्यां देवं प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ब्रह्मणे नमः मध्ये मध्ये पानीयमुत्तराभूषणं जलं समर्पयामि हस्तौ प्रक्षालनम् आरारदिक्यमा ज्वालामालिन्यै नमः ह्रीं नमः शरवोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि ओमिदग्गुं हविः प्रजाननं मे अस्तु दशवीरग्गुं सर्वगणग्गो स्वस्ताय आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्नेः प्रजां बाहुलं मे करोत्वन्नं पयोरेतो अस्मासु धत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपिकाम् आरारदिग्यमहं गुरु मे वस्य मे वरदा भव कर्पूरनिराञ्जनं समर्पयामि जलेन शीतलीकरणं पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनम् आरारदिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमयजं ददेवास्तानि धर्माणि प्रथमान्यासं न तेहणागं महिमाणः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम् गंगा गंगेति यो ब्रूयात् योजनानां सदैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति नाना सुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ जे तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिनः तेघाग्मुसहस्रयो जने बधन्वा नितन्मसि नमः सर्वितार्थाय जगदाधारहेतवे साष्टाङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेवा शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी हस्ते जलं गृहीत्वा अनेन कृतार्जनेन पूजनेन मादेश्वरि गंगा देवी पूजन प्रियतां नमः सत्याः सन्तु यजमानस्य कामाः बोलिए गंगा माता की जय नमः पार्वती पदये हर हर महादेव।